नादाय नमः, लक्ष्मी वेंकटेशाय नमः, लक्ष्मी नरसिंहाय नमः, लक्ष्मी हयग्रीवाय नमः, लक्ष्मी बटुकवामनाय नमः, लक्ष्मी गजेंद्र मोक्षाय नमः, तुलसी शालग्रामाय नमः, गोदा रंगनाथाय नमः, सीता रामचंद्राय नमः, राधा कृष्णाय नमः, बद्री विशालाय नमः, ओम मुक्ति नारायणाय नमः, ओम वरदराजाय नमः, जगन्नाथाय नमः, यज्ञनारायणाय नमः, आदिकेशवाय नमः, श्रीवेदाय नमः, श्रीमद् रामायणाय नमः, श्रीमद्भागवत महापुराणाय नमः, श्री विष्णु पुराणाय नमः, श्रीमद्भगवद्गीताय नमः, रामचरितमानसाय नमः, वैदिक सनातन सद्ग्रंथाय नमः, वैदिक सनातन सद्धर्माय नमः, वैदिक सनातन सदयाचार्याय नमः, अस्मद्गुरुभ्यो नमः, अस्मद् परम गुरुभ्यो नमः, अस्मद् सर्वगुरुभ्यो नमः, श्रीमते रामानुजाय नमः, श्री परांकुशदासाय नमः, श्रीमद् यामुन मुनये नमः, श्री राम मिश्राय नमः, पुंडरीकाक्षाय नमः, श्रीमन्नाथ मुनये नमः, श्रीमते सदगोपाय नमः, श्रीमते विश्वक्सेनाय नमः, ओम श्री ऐ नमः, ओम श्रीधराय नमः, ओम श्री प्रतिवाद भयंकर महागुरवे नमः, अनंताचार्य श्री गादी स्वामिने नमः, परमाचार्य श्री रामकृष्णाय नमः, ओम विश्वबंध जगदाचार्य श्रीमद् विश्वक्सेनाचार्य अस्मदाचार्य पूज्य गुरुदेव श्री त्रिदंडी स्वामिने नमः, ओम श्री ऐ नमः, अमृतोद्भवाय नमः, कमलाय नमः, चंद्र सौंदर्याय नमः, विष्णु पत्न्यै नमः, वैष्णव्यै नमः, वरारोहाय नमः, ओम हरिवल्लभाय नमः, ओम सारगणयै नमः, देवदेवकायै नमः, लोकसुंदर्यै नमः, ओम महालक्ष्म्यै नमः, ओम महालक्ष्म्यै नमः, ओम महालक्ष्म्यै नमः, ओम नृत्यवाद्यादि गीतादि पुराण पठनादि राजोपचारै सकलै संतुष्टो भव राघव, संतुष्टो भव राघव, संतुष्टो भव माधव, संतुष्टा भव माधवी, संतुष्टो भव देशिक, संतुष्टो भव आचार्य। मकरार के गुरु दर्शे तीर्थे चैत्र देवने सीधाश्रमे समजातं लक्ष्मी नारायणं भजे। श्रीकांताय देवाय कल्याण अर्थिनां श्री वैकुंठ निवासाय श्रीनिवासाय मंगलम। लक्ष्मी स विभ्रमालोल शुभ्रो विभ्रम चक्षुषे चक्षुषे सर्वलोकानां वेंकटेशाय मंगलम। श्री वैकुंठ विरक्ताय स्वामी पुष्करणी तटे रमया रममाणाय वेंकटेशाय मंगलम। आजन्मना कुट शब्दात् स्तन्यादन विलासने श्री सानुभव पुष्टाय षट्कोपाय मंगलम। कूरेश कुरुकानाथ दाशरथ्यादिदेशिकै तक्षिष्यावर्धने तस्मै यतिराजाय मंगलम। मंगलाशासन परमदाचार्यो पुरोगमै सर्वैश्वपुरवाराचार्यै सत्कृतायास्तु मंगलम, सत्कृतायास्तु मंगलम। सर्वदेश दिशा काले सोऽव्याहत पराक्रमा रामानुजार्य दिव्याज्ञा वरदता मयि वरदता रामानुजार्य दिव्याज्ञा प्रतिभासरमुज्ज्वला दिगंत व्यापिनी भूयात् शाही लोकहितैषिणी श्रीमन्न श्रीरंग श्रियमनभद्रवामनुदिनं संवरदय। नमः श्रीशैलनाथाय कुन्तीनगर जन्मने प्रसाद लब्ध परम प्राप्य कैङ्कर्यशालिने श्रीशैलेशदयापात्रं धीभक्त्यादिगुणाढवं यतीन्द्र प्रमुडं वन्दे रमयामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां योनितमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्त्राणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धो रामानुजस्य चरणौ शरणं प्रपद्ये। माता पिता युवतयस्तनया विभूति सर्वं यदेव नियमेन मदन्वयानाम् आदर्श न कुलपतेर्वकुलाभिरामं श्रीमत्वदङ्घ्रिजुगलं प्रणमामि मूर्धना। भूतं सरस्मदावय भट्टनाथं श्रीभक्तिसारकुलशेखरयोगिवान् भक्ताङ्गिरेणुपरकालयतीन्द्रमिश्रां श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं। गुरुमुखमनधीत्य प्राहवेदानुशेषान् नरपतिपरिक्लिप्तं शुल्कमादातु कामः। ससुरममरवन्द्यं रङ्गनाथस्य साक्षात् दियकुलतिलकं तं भीष्मशीतं नमामि। अस्मद्देशिकमस्मदीय परमाचार्यानुशेषान् श्रीमल्लक्ष्मणयोगिपुङ्गवमः पूर्णमुनिव्यामुनं रामं पद्मविलोचनं मुनिवरं नाथं शरद्वेषिणं सेनेशं श्रियमिन्दिरासहचरं नारायणं संश्रये। कान्तस्ते पुरुषोत्तम प्रणिपति शय्यासनं वाहनं वेदात्मा वियगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरप्रजासदयितस्त्वद्दासदासीगण श्रीरीते वचनामते भगवती ब्रूम कथं त्वां भयम्। आकारत्रयसम्पन्नामरविन्दनिवासिनीम् अशेष जगदीशित्रीं वन्दे वरदवल्लभाम्। आकारत्रयसम्पन्नामरविन्दनिवासिनीम् अशेष जगदीशित्रीं वन्दे वरदवल्लभाम्। कमलाकुजचूचुककुङ्कुमदो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विय इव वेङ्कटशैलपते। सचतुर्मुख खड्मुख पञ्चमुख प्रमुखाखिलदैवतमौलिमणे शरणागतवत्सलसारनिधे परिपालय मां मृगशैलपते। विना वेङ्कटेश न नाथो न नाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयक्ष प्रयक्ष। अज्ञानिनाम यादोषान् शेषान् वेदानरे समस्वतं समस्वतं शेषशैलशिखामणे ईशानां जगतोऽस्य वेङ्कटपते। विष्णु परां प्रेयसी तद्वक्षस्थलनीतवासरसिकां तच्छान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवजुगां पद्मासनस्थां श्रियं वात्सल्याद्गुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं वन्दे जगन्मातरम्। मन्दाकिनी सलिलसेक्तपदारविन्दं दिव्याब्जचक्रसुगदाब्जकरारविन्दं ब्रह्मेशशेषभियगेशसमरजिदाङ्गं सीताश्रमस्तमनिशं भगवन्तमीडे। बौद्धान्धकारपरिहारदिवाकराय श्रीवैष्णवामुनिधिपूर्णनिशाकराय आद्वैतवादिकरियुतमृगाधिपाय तस्मै नमः सततं यति पुङ्गवाय। त्रिदण्डहस्तं सितयज्ञसूत्रं कासाय वस्त्रं लसदोर्धपुण्ड्रं रथाङ्गशङ्खाङ्कितवाममूलं रामानुजार्यं शरणं प्रपद्ये। श्रीवत्सवंशकलशोदधि पूर्णचन्द्रं श्रीकृष्णसूरिपदपङ्कजभृङ्गराजं श्रीरङ्गवेङ्कटगुरुतमलब्धबोधं भक्त्या भजामि गुरुवर्यमनन्तशौरिं। कासायं यज्ञसूत्रं शुचिवपुषि तथा चोर्धपुण्ड्रं च बाले यस्यास्ते दक्षस्ते कलिकुमतिगिरीन्द्रेन्द्र वज्रं त्रिदण्डं संसाराग्नि प्रशान्त्यै मृतजलममलं दारुपात्रं पवित्रं श्रीविश्वक्सेन सूरे पदकमलयुगं श्रेयसे संश्रयामि। अमर्याद शूद्रश्चलमतिरसया प्रसवो कृतघ्नो दुरमानि स्मर परवशो वञ्चन पर निशंस पापीश कथमामित दुःखजलदे रपारादोत्तीर्णस्तव परिचरेयं चरणयो तव परिचरेयं चरणयो। श्री लक्ष्मी नारायण भगवान की, स्वामी जी महाराज की। नारायण। श्रीमन नारायण नारायण नारायण, श्रीमन नारायण।